ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षट्विंशतितमं दशकम् गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यकण्ठाधिराजः त्वद्भक्तात्मा चान्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम् कुम्भोद्बोधिः सम्पृतः क्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति चक्वाथैनं प्रत्यगात्सोऽपि लेभे अस्ति दत्वन् तत्स्मृति व्यक्तिधन्यम् दुग्धाम्भोधे मध्यवाजित्रिकूटे क्रीडन् शैले बुधमोयौ वशाभिः सर्वा जन्तूनत्यवतिष्ठ शक्त्या त्वद्भक्तानां पुत्रनोत्कर्षलाभः तेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मदातः यूथैः साधन् त्वत्प्रणन्नुभिरेमे हुहुस्तावदेव बलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे चान्यर्थं हि श्रान्तितोऽसि स्वकानाम् तत्सेवाया वैभवादुर्निरोधम् युध्यन्तन्तौ वत्सराणां सहस्रम् प्राप्ते काले त्वत्पदैगाग्यसिद्ध्यै नक्राक्रान्तं हस्तिवद्यौ व्यथास्त्वम् आतिव्यक्तप्राक्तनज्ञानभक्तिः कुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठम् स्तोत्रं श्रेष्ठं सोन्वगादीपरात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् साक्षारूढः प्रेक्षितो भूपुरस्तात् अस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवद्यं यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतत् तत्तन् वाञ्च प्रगेहे गाये सोऽयं भूयसे श्रेयसे स्यात् युक्त्वैनन्देन साधं गतस्त्वं विष्णौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ सप्तविंशतितमं दशकम् क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वाससुरा निपदाप्त दिव्यमाल्यम् शक्रा स्वयमुपदाय तत्र भूयः नागेन्द्र प्रतिमृतिदेशशापशक्रन् काक्षान्तिस्पदितर देवतांशजानाम् शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः
निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिम् पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैसुरौघे मन्थानं नयति मदेन मन्दराद्रिम् हस्तेऽस्मिन् पदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिंवरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारी क्षुब्धाद्रौ क्षुभितचलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनु कठोरपृष्ठाम् वज्रातिस्थिरतरकत्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे कुहरगदेन वश्मना त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधोद्धृतमिह सम्मदेन सर्वे आविश्यद्रितय गणेऽपि सर्पराजे वैवश्यं परिशमयन्नविवृतस्तान् उद्दामभ्रमणजवो नमद्गिरीन्द्रन् यस्थैकस्थिरतरहस्तपङ्कजन् त्वाम् अभ्रान्ते विधिगिरशादयः प्रमोदात् उद्भ्रान्तानुगुरुपादपुष्पवर्षाः दैत्यौखे भुजगमुखानिलेन तप्ते तेनैव त्रिदशुकुलेऽपि किञ्चिदाते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुतिविनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्वङ्करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ अष्टविंशतितमं दशकम् लक्ष्मी स्वयंवरवर्णनम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तु दिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियातम् विमथत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यथा श्रिधामन् अयरत्नमभूदधे भरत्नम् द्युतरुश्चाप्सरसुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः कयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारी
सकलो बहुधाभिषेचनीयैः ऋषयस्तां श्रुतिकीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्कैरवपूषिताङ्गवल्ली मणिकुण्डलपीतचेलहारप्रमुखैस्तामरादयोन्वपूषन् वर्णस्रजमातभृङ्गनादां दद दधती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वां कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिथैनां भुवनानां जननी न मन्यभावाम् वधुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमाददानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदा स्वमोहिनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुतसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितो पुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलातिं हरमारुतालयेश इति श्रीमन्नारायणीये लक्ष्मी स्वयंवरवर्णनम् अमृतमतने कालकूटोद्युत्पत्तिवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनत्रिंशतितमं दशकम् देवानाम् अमृतो बलब्धिप्रकारवर्णनम् उद्गच्छस्तव करादमृतं हरत्सु दैत्येषु नुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहाद्विजाबभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वम् पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामि मामिथ्यारूढरागविवशानभियाचतो मोन् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि शुविश्वसितानतानि मेधात्सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सह त्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समदासुतान्ताम् अस्मास्मियं प्रणयिनित्यसुरेषु तेषु दोषं स्थितेष्वथ समाव्यसुतान् सुरेषु त्वं भक्तलोकवशवो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधौ व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा कदे त्वयि सुरैः खलु देव्य गृह्णन् घोरेऽथमूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे तव त्वमिहाविरासीः त्वङ्काननेमिमथमालिमुखान् जघन्त शक्रो जघान बलिजं धवलान् सपाकान् दुष्कात्र दुष्करवधेन मुचौ च लूने
धेनेन नारद गिराण्यरुणोरनन् त्वम् योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजयात जगदः पदन्ते स्तुत्वा ब्रवीद भीमतन्वमतोर्विरोधाः आरामसीमणि च गण्डुगघातलीला घातलीला लोलायमाननयनाङ्कमणिं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसना मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्ष विकसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ इति श्रीमन्नारायणीये एको देवानाम् अमृतोपलब्धिप्रकारवर्णनं नाम एकोनत्रिंशतमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम् चक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीम् चक्रे वशे स तव चक्रमुखादभीतः पुत्रातिदर्शनवशाददितिर्विषण्णा टङ्काश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि वयोव्रताख्यं साद्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः कङ्काशपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूथ च प्रकट वैष्णव दिव्यरूपम् साद्वादशी श्रवण पुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले घृततूर्यघोषे वत्वाञ्जलिं जय जयेति नुतः पितृभ्याम् सन्तक्षणे पटुतमौ वटुरूपमाधा तावत् प्रजापतिमुखैरुपनीयमौनी दण्डाजिनाक्षबलयादिभिरच्यमानः देदीप्यमानवपुरीश कृदाग्निकार्यः सम्प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गाद्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मधिरणार्थ विवादधानः दण्डं च दानवचने शिवसन्निधातुम् तानर्मदोत्तरतटे हयमेधशालाम् आशेधुषित्वयि रुचा तव रुद्धनेत्रैः पास्वान् किमेष दहनोऽनुसनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्भिर्महसाभिभूतैः सत्त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुहृदी परिनिज्य पादौ तत्तोऽयमन्वधुतमूर्धनितीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुदति तन्दितोऽपि देभे यत्
यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्त्वौ विभो गुरुपुरालय पालयेताः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशतमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि कामाराध्यन्न चितरचयन्नञ्जलिं सञ्जगाद मत्थ किं ते समभिलषितौ विप्रसूनो वदत्वम् विक्तं भक्तं भवनमवनीवापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वम् सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मां त्रिपदमिह कीयाचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुने यालवत्वां सदृप्यन् यस्मादर्पा त्रिपदपरिपूर्त्यक्ष्म विक्षेपवादान् बन्धन् चासावगमदतर्पोऽपि गाढोपशान्त्यै पादत्रय्यायति न मुदितो विष्टपैर्नापि दुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथ तोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेवापभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्य दत्तपाद्याय दुःख्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वम् निःसन्देहन्दिति कुलपदौ वैद्यशेषार्पणं तत् यातन्वाने मुमुचुरुषयस्नामराः पुष्पवर्षम् दिव्यं रूपं तव च ददितं पश्यता विश्वभाजाम् उच्चैरुच्चैरवृथदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैरसि च दपुनाद्यज्जलौ विश्वलोका हर्षोत्कर्षात् सुबहुननृते केचरैरुत्सवेऽस्मिन् भेरिन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली ता वै दैत्यास्त्वनुमतिमृते भर्तुराब्धयुक्ताः देवोपेतैर्भवतरुचरैः सङ्गता भङ्गमापन् कालात् मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किवो युद्धैरिति बलिगिरातीतपातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः तातीकन्दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तभित्वाम् तर्कोचित्यै विहितमखिलन् दैत्यसिद्धोऽसि पुण्यैः
लोकस्ते स्तोत्रिदव विजयी वासवत्वञ्च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णाबलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्दोद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्सखिलमत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिपद्दुः नदीजले तत्पयतस्तदा तस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्चकितौ विलोक्य निन्ये भूपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम् वापी सरश्चानशिशेष विभो त्वम् योगप्रभावाद् भवदाज्ञैव नीतस्ततस्त्वं मुनिना पयोधिम् हृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमासेति वदन्नयासीः प्राते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः साथमपारवारिम् युद्धूर्णमाणशरणं ययौ त्वाम् धरान्वदादेशकरीमवाप्ताम् नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतिं योजनलक्षदीर्घां तथानमुच्चैस्तरतेज तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं पवन्तुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारी कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यम् अनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तम् निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे तदानः प्रभज्यनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।